गणेश अष्टोत्तर शतनामावली। ओं गजाननाय नमः। ओं गणाध्यक्षाय नमः। ओं विघ्नराजाय नमः। ओं विनायकाय नमः। ओं द्वैमातुराय नमः। ओं द्विमुखाय नमः। ओं प्रमुखाय नमः। ओं सुमुखाय नमः। ओं कृतिने नमः। ओं सुप्रदीपाय नमः। ओं सुखनिधिये नमः। ओं सुराध्यक्षाय नमः। ओं सरारज्ञाय नमः। ओं महागणपतये नमः। ओं मान्याय नमः। ओं महाकालाय नमः। ओं महाबलाय नमः। ओं हेरम्बाय नमः। ओं लम्बाजटाराय नमः। ओं ह्रस्वग्रीवाय नमः। ओं महोदराय नमः। ओं मदोत्कटाय नमः। ओं महावीराय नमः। ओं मन्त्रिणे नमः। ओं अग्नलस्वराय नमः। ओं प्रमादाय नमः। ओं प्रथमाय नमः। ओं प्राज्ञाय नमः। ओं विघ्नकर्त्रे नमः। ओं विघ्नहन्त्रे नमः। ओं विश्वनेत्रे नमः। ओं विराट्पतये नमः। ओं श्रीपतये नमः। ओं वाक्पतये नमः। ओं शृङ्गरिणे नमः। ओं आश्रितवत्सलाय नमः। ओं शिवप्रियाय नमः। ओं शीघ्रकारिणे नमः। ओं शाश्वताय नमः। ओं बलाय नमः। ओं बलोत्थिताय नमः। ओं भवात्मजाय नमः। ओं पुराणपुरुषाय नमः। ओं पूष्णे नमः। ओं पुष्करोत्सिप्तवारिणे नमः। ओं अग्रगण्याय नमः। ओं अग्रपूज्याय नमः। ओं अग्रगामिने नमः। ओं मन्त्रकृते नमः। ओं चामीकरप्रभाय नमः। ओं सर्वाय नमः। ओं सर्वोपास्याय नमः। ओं सर्वकर्त्रे नमः। ओं सर्वनेत्रे नमः। ओं सर्वसिद्धिप्रदाय नमः। ओं सर्वसिद्धिये नमः। ओं पैच्छहस्ताय नमः। ओं पार्वतीनन्दनाय नमः। ओं प्रभवे नमः। ओं कुमारगुरवे नमः। ओं अक्षोभ्याय नमः। ओं कुजरासुरभजनाय नमः। ओं प्रमोदाय नमः। ओं मादकप्रियाय नमः। ओं कान्तिमते नमः। ओं धृतिमते नमः। ओं कामिने नमः। ओं कपिद्धवनप्रियाय नमः। ओं ब्रह्मचारिणे नमः। ओं ब्रह्मरूपिणे नमः। ओं ब्रह्मविद्यादिदानभुवे नमः। ओं जिष्णवे नमः। ओं विष्णुप्रियाय नमः। ओं भक्तजीविताय नमः। ओं जितमन्मदाय नमः। ओं ऐश्वर्यकारणाय नमः। ओं ज्यायसे नमः। ओं यक्षकिन्नरसेविताय नमः। ओं गजसुताय नमः। ओं गणाधीशाय नमः। ओं गम्भीरनिनादाय नमः। ओं वटवे नमः। ओं अभीष्टवरदायिने नमः। ओं ज्योतिषे नमः। ओं भक्तनिधये नमः। ओं भावगम्याय नमः। ओं मङ्गलप्रदाय नमः। ओं अव्यक्ताय नमः। ओं अप्राकृतपराक्रमाय नमः। ओं सत्यधर्मिणे नमः। ओं सखये नमः। ओं सरसाम्बुनिधये नमः। ओं महेशाय नमः। ओं दिव्याज्ञाय नमः। ओं मणिकिङ्गिणीमेखलाय नमः। ओं समस्तदेवतामूर्तये नमः। ओं सहिष्ठवे नमः। ओं सतोदिताय नमः। ओं विघातकारिणे नमः। ओं विश्वदृशे नमः। ओं विश्वरक्षाकृते नमः। ओं कल्याणगुरवे नमः। ओं उन्मत्तवेषाय नमः। ओं अपराजिते नमः। ओं समस्तजगदाधाराय नमः। ओं सर्वेश्वरप्रदाय नमः। ओं आक्रान्तचिदिचित्प्रभवे नमः। ओं श्री विघ्नेश्वराय नमः।